पूर्वपक्षः प्रकरणानुवृत्तिसमर्थेन तत् तत् सत्येन इति तृतीया विभक्तिः अत्र न स्यात्, तथा सति सत्येन इति तृतीया न स्यात् इति चेत् न द्वितीयार्धे तृतीया प्रयोग इति वा सत्यवचनेन सह। सत्येन तत्र वचनम् इत्यस्य किम् अध्याहारः क्रियते। वचनम् इति वाक्यशेषत्वेन अत्र गृहीते सति सत्यवचनेन सह योति वदति विवक्षया सहयुक्ते अप्रधाने तृतीया प्रयोग इति वा तदुपपत्तेः। तो सत्ये और वचने तत्र अप्रधाने अनयोः अप्रधाने तृतीया भविष्यति। तो सत्येन सहयुक्ते अवधाने द्वितीया प्रयोग दर्शनात् जीवो भूमि इति पक्षे स एव अधस्तद्वपरिष्टाद् इत्यादिना उच्यमानं व्यापित्वं न संगच्छता इति चेत् न। ये पूर्वपक्षः इदानीं वर्तते। ये सत्यं जीवो भूमा इति पक्षे स एव अधस्तात्, तत्र जीवो भूमा इति पक्षे जीवस्य सर्वव्यापकत्वं भुवादि आधारत्वं तु न सिद्ध्यति। तो इति चेत् न निवृत्त आवरणानां तस्यैव जीवस्य यावत् बन्धः यावत् जीवः बद्धः तावत् ये आगमिकानां मते केषाञ्चित् ये अस्मिन् किमुच्यते मातृकाचक्रविवेके जीवशिवः और परमशिवः, जीवशिवः और परमशिवः इति भेदः वर्तते। यावत् जीवत्वं यावत् पाशबद्धः तावत् तस्य सर्वव्यापकत्वं नापि स्यात्, किन्तु पाशमुक्तस्य सर्वव्यापकत्वं तु अस्त्येव। इति चेत् निवृत्तावरणानां युक्ति अवस्थाम् अधिकृत्य मुक्त अवस्थाम् अधिकृत्य तत्र हि नान्यत् पश्यति इत्यादिना यस्मिन् निरतिशय आनन्दे अनुभूयमाने किमपि अन्यत् नानुभूयत। नान्यत् शृणोति, नान्यत् वदति, नान्यत् जानाति, नान्यत् शृणोति इत्यादिभ्यः यतो हि सर्वव्यापकत्वात् आत्मव्यतिरिक्तस्य सद्वितीयत्वाभावात् अन्यं न उपलभति इति अस्य भावार्थः। ततश्च मुक्त्यवस्थायां धर्मज्ञानं विकासेन व्यापित्वम् अस्ति जीवस्य, तदैव तस्य व्यापित्वम्। यावत् जीवाभिमानी तावत् तु संकुचिता कर्ता भोक्ता संसरणशीलः संसारी सुखी दुःखी वा भवतु। यावत् यदि स एव जीवः यदि परमेश्वराभेदेन स्वात्मानं जानाति तो परमेश्वररूपः एव तस्य द्युभुवादि आयतनत्वं, परमेश्वर अनुरूपम् एव तस्य द्युभुवादि आयतनं सर्वभूतात्मकत्वम् अपि अंजसैव सिद्ध्यति। हाँ, नारायण। ततश्च मुक्त्यवस्थायां धर्मज्ञानविकासेन व्यापित्वम् अस्ति जीवस्य, तदैव तस्य व्यापित्वम् अहमेव अधस्ताद् इत्यादिना स्पष्टीक्रियते। ये पुरा नान्यत् शृणोति नान्यत् जानाति नान्यत् पश्यति नान्यत् शृणोति नान्यत् जानाति, तदनन्तरम् अहमेव अधस्तात् अहमेव ऊर्ध्वम् अहमेव अधस्तात् इत्यादि आत्मनः सर्व जीवभावस्य अभावे आवरणानां निवृत्तौ मुक्तः सन् स एव आत्मानं सर्वात्मत्वेन जानाति। तो एवं न वक्तव्यं यदि जीवस्य सर्वव्यापित्वं न भवति, न संगच्छति। औपण्यजी, शिवमणिजी। प्रणम्यन्ते स्वामिचरणः। नारायण। पठितुं शक्यते? जी स्वामिचरणः, उद्घाटयामि। अच्छा। पृष्ठसङ्ख्या किं प्रचलति स्वामिचरणः? पृष्ठसङ्ख्या वर्तते 13,414।
तमे पृष्ठे जी और श्रीकंठ भाष्ये भौमाधिकरणं चलति भौमाधिकरणस्य इदानीम् अस्माभिः प्राप्ते ब्रूम त्रिवार्गमणिदीपिका विचार्यते जी स्वामीचरण इति उपपादनीयम् इतः अग्रे यत्र नान्यत् पश्यति इत्यादिना यस्मिन् निर्दिशयानन्दे अनुभूयमाने किमपि अन्यन्नानुभूयते। तो निर्दिशये नाम सद्वितीयत्वाभावे एव यदि आनन्दे निर्दिशये आनन्दे सातिशयत्वे एव कस्यचित् अन्यस्य तत्र प्रसंगः कथम् जी संसारदशायां जीवस्य तदनुभवाभावात् ततश्च मुक्ति अवस्थायां धर्मज्ञानविकासेन व्यापित्वम् अस्ति जीवस्य तदेव तस्य व्यापित्वम् अहमेव अधस्ताद् इत्यादिना स्पष्टीक्रियते। अन्यथा इतः अग्रे पठ्यते प्राक् स एव अधस्ताद् इत्यादौ तद्वदेन परोक्षतः यत्र नान्यत् पश्यति नान्यत् शृणोति नान्यत् विजानाति इत्यादि तद्वदस्य तस्मिन् किमासीत् अस्मिन् आसीत् तत्पदेन परोक्षतया निर्दिष्टः आसीत् भूमा तत्पदेन परोक्षतया निर्दिष्टो जीवो भूमा न भवति इति शङ्क्येत न भवति इति शङ्क्येत प्रत्युत भूमा एव परमात्मा इति पक्ष एव अहमेव अधस्ताद् इत्यादि अन्वयित्वेन आत्मैव अधस्ताद् इत्यादि पुनरुक्तत्वेन च न तत्र सङ्गच्छते। अहमेवेदं सर्वम् इत्येतत् पर्यन्तं जीवस्य अवान्तरप्रकरणम्। अग्रे पठ्यताम् अथात आदेशः अथात आत्मादेश इत्यारभ्य शोकतरणयोपदेष्टव्यस्य परमात्मनः निरूपणमिति स्वीकारे तु सर्वं सङ्गच्छते। मुक्तिहेतुदर्शनविषयत्व सर्वकारणत्वादेः परमात्मलिङ्गस्य आत्मदेशाधिकारान्तरमेव अनन्तरमेव श्रवणात् भूमाधिकारे तद् अश्रवणात् अश्रम ननु तत्र स भगवः कस्मिन् प्रतिष्ठित इति प्रश्ने स्वमहिम्नि इति उत्तरं श्रूयेत इति चेत् सत्यं श्रूयते न तु तत्परमात्मलिङ्गं किन्तु जीवलिङ्गमेव। तदनन्तरं यदि वा न महिम्ना इति भूमो वर्णितं स्वमहिमप्रतिष्ठितत्वं प्रतिषिध्य तत्र हेतुत्वेन गो अश्वमिह महिमा इति आचक्षते। हस्तिहिरण्यं दास भार्ये क्षेत्राणि आयतनानि इति प्रकृतभूम विषये गवास्वादीनां महिमत्वोक्तेः। भूम्नो जीवत्वे हि राजादिविभूतित्वेन प्रसिद्धानां तेषां महिमत्वोक्तिः संगच्छते। महिमोक्तिः संगच्छते। जी तस्य परमात्मत्वे स्वस्य महिमानमिति बीजशोक इत्यादौ तन्महिमत्वेन प्रसिद्धानि सत्यसङ्कल्पत्वानि तथोच्चेरन्। तस्माद् अवान्तर प्रकरणे परमेश्वरस्य कथञ्चिदपि न प्रसक्तिरिति भावः। एवञ्च भूमा जीव एव इति तस्मिन् निरतिशयानन्दरूपे अनुभूयमाने अन्यान् अनुभवस्य श्रुत्योक्ततया परमेश्वरस्य अपि प्रकारेण निरतिशयानन्दरूपत्वेपि तस्य मुक्तानुभाव्यत्वायोगान्न तस्य मुक्तगम्यता इति पूर्वाधिकरणाक्षेपेण प्रवृत्तं पूर्वपक्षम् उपसंहरन् सिद्धान्तं प्रतिजानीते अत इति। सौत्रं संप्रसाद शब्दं व्याकुर्वन् प्राणो भूमा इति पूर्वपक्षो जीवविषयो न प्राणवायु विषय इति पूर्वपक्षाभिप्रायं व्यक्तीकरोति संप्रसादात् इति। संप्रसीद इत्यस्याम् अवस्थायां संप्रसीदति इति अस्य आप्तावस्थायाम् इति अस्य इति संप्रसीदति इति अवस्थायाम् एवं अस्य विच्छेदः एवं समीचीनं
संप्रसीदति अस्याम अवस्थायाम जीव इति संप्रसादात् किम संप्रसादः सुषुप्तिः। ये संप्रसादः ये पुरा जीव विषयो न प्राणवायु इति पूर्वपक्षाभिप्रायम् आदौ प्रोक्तम्। तत्र आसीत् साहचर्यात्, जीव प्राणसाहचर्यात् जीवस्य एव तत्र प्रसंगः। किन्तु अत्र जीव विषय पूर्व प्राणो भौमा इति पूर्वपक्षः, जीव विषयो न प्राणवायु विषय इति पूर्वपक्षाभिप्रायं व्यक्तीकरोति। ये संप्रसाद इति पूर्वपक्षे एव यावत् एतावता वर्तते। संप्रसीदति अस्याम् अवस्थायां सदा सौम्य संपन्नो भवति, तद्भवति संप्रसादः। अस्मिन् अवस्थायां जीव इति संप्रसादः सुषुप्तिः। तद्वत् तद्वत्वाद्वा तदवत्वाद्वा मुक्तौ विशुद्धि विशुद्धि भाक्त्वा अस्ति। विशुद्धि भाक्त्वाद्वा तद्वत्वाद्वा तद्वत्वं सुषुप्तिः संप्रसीदति, अर्थात संप्रसीदति अस्याम अवस्थायां जीवः इति संप्रसादः सुषुप्तिः। जो सुषुप्ति हेतुकेन यद्वा मुक्तौ विशुद्धि भावत्वात् वा मुक्तौ मोक्षदशायां तत्र विषादाद्यभावात् संप्रसादः संप्रसीदति जीवः परमानन्दं प्राप्तं भवति। प्राप्त इव संप्रसादो जीवः स एष संप्रसादात्, स एष संप्रसादात् इति श्रुति प्रयोजक श्रुति प्रयोग श्रुतिप्रयोगावगतः श्रुति प्रयोगावगत ऊर्ध्वम् इत्यनेन सौत्रोधि अधिशब्दोधिक अधिकपरतया व्याख्यातः। धूमविद्यायामेव हि ततः त ऊर्ध्वे वक्ष्यामि इति ऊर्ध्वशब्दो अधिके दृष्टः। ननु भूमा परमेश्वर इति साध्ये जीवाद् अधिकत्वे नोपदिष्टत्वाद् इति हेतु महतः परमव्यक्तम् इति श्रुतौ जीवाद् अधिकत्वेन निर्दिष्टे शरीरे व्यभिचारात् व्यभिचारित्याशंक्य व्यभिचार इति आशंक्य विशेषयति आत्मांतर। महता परमव्यक्तः श्रुतिरपि वर्तते स्मृतिरपि वर्तते। जी। इंद्रियेभ्यो परा यर्था यर्थेभ्यश्च परम मनः मनसस्तु परा बुद्धिर्बुद्धिरात्मा महान् परः। महता परमव्यक्तम् अव्यक्तात् पुरुषः परः पुरुषात् न परं किंचित् सा काष्ठा सा परागतिः इति श्रुति यत्र कश्चित् व्यत्यासः वर्तते अस्माकं पाण्डुलिप्यां। जी स्वामीचरण। चलो अग्रिम पठ्यते होता तथैव पठ्यते निगदेन। जी। आगे बताओ। येन इति एतावदेव विवक्षितं प्रतियोगिनो जीवस्यापि आत्मत्वाद् अन्तरशब्दः प्रयुक्तः। सा च जीवाधिकत्वेन उपदिष्टत्वं हेतुः इति न व्यभिचार इति भावः। निरतिशय सुख वर्णन परस्य भूमोपदेशात्मविषयत्वं स्पष्टमिति हेतौ अपेक्षितमपि तद्विशेषणं सूत्रे न कृतम्। जीवाद् अधिकत्वेन भूमा केन वाक्येन उपदिश्यत इति आकांक्षायाम् आह एष इति। एष तु वा अतिवदति यः सत्येन अतिवदति इत्यत्र तु शब्दः सत्य शब्दाभ्यां प्राणातिवादिनः अन्यः सत्यातिवादी प्रतीयते। अपशवो वा अन्ये गो अश्वेभ्यः पशवो गो अश्वाः इत्यत्र पशवन्तरेभ्यो गो अश्वानाम् इव प्रकृतिप्राणातिवादिनः सत्यातिवादितः प्राशस्त्यं च प्रतीयते। प्रकृत प्राणातिवादिनः प्रकृतः प्रसक्तः अत्र प्राणातिवादिनां प्रसंगः वर्तते प्रकरणं। तो प्रकृत प्राणातिवादिनः सत्यातिवादिनः सत्यादिवादितः प्राशस्त्यं च प्रतीयते। जी। गोअश्वेभ्यः पशवो गोअश्वाः अपशवो वा अन्ये। ग्राम्य अरण्य अन्ये सर्वे
ये गर्दभ उष्ट्र इत्यादीनाम् अपशुत्वम्। जी। पशुवन्तरेभ्यो गोवश्वानामेव प्रकृतप्राणातिवादिनः सत्यातिवादितः प्राशस्त्यं राक्षसं च प्रतीयते। ये केवलं प्रति तत्र प्राणातिवादिनम् उपेक्ष्य सत्यातिवादिनः प्राशस्त्यं केवलं तत्र केवलं ये स्थूलेक्षिकया इव प्रतीयते। जी। सत्यस्यापि आधिक्येनैव अत्र अस्ति समझना ततस्य तत एतस्य प्राशस्त्यं तदतिवदन् निमित्तात् प्राणात् एतद् अतिवदनं निमित्तस्य सत्यस्यापि आधिक्येनैव पर्यवस्यति इत्यनेन वाक्येन अर्थात् जीववाक्याधिकत्वेन भूमा उपदिश्यते। उपदिश्यते। न च अत्र एष तु वा अग्निहोत्री इति वाक्यन्यायावतारः। वाक्यन्यायावतारः एष तु वा अग्निहोत्री। तत्र अग्निहोत्रिणः सत्यत्वं तद्वदत्र सत्येन अतिवदति इत्यत्र तादृशः प्रसङ्गः नास्ति। यथा अग्निहोत्रिणः सत्यवादिनः भवन्ति, असौ एष त अग्निहोत्रः अत एव सत्यं वदति, तद्वदत्र सत्येन अतिवदति। तो तत्र प्राणात्मवादिनः सत्येन अतिवादी न भवति इति तत्र अभिप्रेयः। अग्निहोत्रप्रसङ्गे ये अग्निहोत्रिणः ते सत्यवादिनः भवन्ति, तद्वत् अत्र सत्येन इति पदस्य अन्यथा अवतार वाक्य इतिवत् वाक्यवद् अन्य वाक्यन्यायावतारः। वाक्यन्यायावतारः अत्र नास्ति। जी। न चात्र अग्रे न चात्र सर्वादौ न वर्तते। जी। हाँ ग्रे तत्र हि द्रव्यदेवतान्तराभावेन अग्निहोत्रान्तरा प्रतीतेः तु स्वारस्यभङ्गः इह वदन निमित्त तत् निमित्त प्राणव्यतिरिक्त सत्य शब्दोक्त महाप्रकरणी रूपातिवाद निमित्तांतर प्रतीतेः तत्स्वारस्य भंगो न युक्तः। तु शब्देन प्राणातिवादी प्रतीयते। अनातिवादिनो अयमतिवादी अतिवादी अन्य प्रसीयते। इति अवशीयते। तुः भवति अवधारणार्थं पूर्वपक्षव्यावर्तनार्थं वा। जी। पूर्वपक्षे यत् प्राणातिवादिनो अयम् अतिवादी अन्यः प्राणातिवादिनम् अपेक्ष्य अन्यः अतिवादी अयम् इति अस्मिन् अर्थे अवसीयते। तु शब्दः सत्यशब्देन च करणविभक्त्यन्तेन परमेश्वरः तत्र निमित्तमिति प्रतीयते। छान्दोग्ये एव तस्य ब्रह्मणो नाम सत्यमिति ब्रह्मनामत्वोक्तेः सत्यशब्दः परमेश्वर एव स्वारसिकः तृतीया विभक्तिश्च करणत्वे। अतः तु शब्द सत्यनाम करणविभक्तिस्वारस्य भंगेन न प्रकृतप्राणातिवादी विषयत्वकल्पनावकाशः। न च अग्रे यद वै विजानात्यथ सत्यं वदति इति इत्यादि दर्शनात् प्राणातिवादी वृतत्वेन सत्यवचन विधि प्रतीयत इति शङ्क्यम्। उपक्रमगत तु शब्दादि स्वारस्यादि अनुरोधेन सत्यं वदति इत्यस्यापि परमात्माति वदन् विषयत्वौचित्यात् सत्यस्य अतिवदने निमित्तत्व विवक्षया तृतीयावद् विषयत्व विवक्षया द्वितीयाया अपि उपपत्तेरिति भावः। यः सत्येन अतिवदति इत्यादिना इति। अत्रत्यादि शब्देन यो वै भूमा तत्सुखं नाल्पे सुखम् अस्ति यो वै भूमा तदमृतम् अथ यदल्पं तन्मर्त्यादि
भूमा अल्पयोः वैषम्यप्रदर्शकवाक्यमपि भूम्नो जीवाधिकत्वोपदेशकवाक्यत्वेन विवक्षितम्। अत्र हि अल्पशब्देन जीववर्ग एव विवक्षितः जडे मुख्यस्य प्रसक्तेः। जीववर्गे सुखसद्भावेऽपि अपशवो वा अन्य इत्यत्र गवाश्वव्यतिरिक्तेषु प्रशस्तपशुत्वनिषेधवत् प्रकृतोत्कृष्टं सुखनिषेधोपपत्तेश्च। अतएव उत्तरत्र अल्पशब्दो जीवपरः। ननु भूमा इव प्रकरणे परमात्मा न प्राण इति सिद्धान्ते भूम्नः सर्वतो भूयस्त्वार्थमेव नामादि प्राणान्तानाम् उत्तरोत्तरभूयस्त्वेन अनुक्रमणमिति चेत् मा एवं न तु तद्युज्यते। तथा सति प्राणाद्भूमन्यपि भूयस्त्वविषययोः प्रश्नप्रतिवचनयोः दर्शनापत्तिः। न हि यदर्थमन्यत् मन्यत् मन्यत् प्र मन्यत् प्रकान्तं तदनुयुक्तिः युक्त इति चेत् मा एवं पूर्वपर्यायेषु अनुक्तस्यातिवादित्वस्य प्राणपर्याये प्रतिपादनेन प्राणस्य सर्वप्रतिष्ठत्वादि उपन्यासेन च प्रकान्तात्मोपदेशः प्राण एव समाप्त इति मत्वा नारदे भूयः पृच्छति सनत्कुमारः प्राणविज्ञानम् अपि उपक्रान्तात्मविषयं न भवति इति न तेन सम्यग् अतिवादित्वं किन्तु सत्येन परमात्मेन इति सत्यविज्ञानं स्वयमेव उपचिक्षेप। अतः सोऽहं भगवः सत्येन अतिवदानि इति पृष्टवते तस्मै विज्ञानमतश्रद्धादि साधनपरम्परया तमेव सत्यं परमात्मानं भूमानम् उपदिदेश इति प्रश्नप्रतिवचनाभावस्य अन्यथा उपपत्तेः। अथात आत्मादेश इत्यारभ्य प्रकरणिनः परमात्मन उपदेश इति पूर्वपक्षेऽपि प्रश्नप्रतिवचनाभावस्य भावस्य अविशिष्टत्वात् च अत्र ये पूर्वपक्षेऽपि प्रश्नप्रतिवचनाभावस्य अविशिष्टत्वात् च ये प्रश्नप्रतिवचनं यदि नारदेन अप्रतिवचनं विना एव नारदेन एवं प्रोक्तं सोऽहं भगवः सत्येन अधिवदानि। यथा गार्गी ब्राह्मणे तु गार्ग्या अतिप्रश्नम् आकर्षीः इति याज्ञवल्क्येन उक्तं तद्वद् अत्र नारदेन किमपि न प्रत्युक्तं। तेनैव किं सिद्ध्यति प्रतिवचनं को आसीत् प्रतिवचनं प्रश्नप्रतिवचनाभावस्य विशिष्टत्वात् च। अस्मिन् प्रकरणे प्रश्ने प्रतिवचनस्य अभावः अत्र विशिष्टं तस्माद् एष तु वै इत्यारभ्य प्राणशब्दोदित जीवान्तरप्रकरणानुवृत्तिशङ्का अनवकाशात् महाप्रकरणौ परमेश्वर एव भूमा इति उपसंहरति तत इति। ततः प्राणशब्दनिर्दिष्टात् जीवाद् अधिक आत्मा भूया परमेश्वर एव। प्राणशब्देन यः यद्यपि उभयोः साहचर्यं तथापि उत्कृष्टत्वापकृष्टत्वतारतम्यं वर्तते जीवप्राणयोः भवति न वा? भवति स्वामिचरण। प्राणशब्दनिर्दिष्टात् जीवात् प्राणनिर्दिष्टात् तत्र भेदात् साहचर्यात् एव प्राण एव जीवः इति उक्तं। प्राणशब्दनिर्दिष्टात् जीवात् आत्मा भूमा परमेश्वर एव। वही तावता किमासीत् भूमाधिकरणम्। भूमाधिकरणस्य सप्तमं सूत्रम्। अष्टमं सूत्रं धर्मोपपत्तेश्च।
भूम्नः परमेश्वरत्वे स्वे महिम्नि इत्यादिकं तत्र अनुपपन्नम् इति पूर्वपक्षः प्रदर्शित आशंका निराकरणार्थम् इदं सूत्रम् यस्य ये पठ्यते श्रीगण्डभाष्यं स जी। भगवः कस्मिन् प्रतिष्ठितः तस्मिन् प्रतिष्ठितः स्वे महिम्न इति आत्मैवेदं सर्वम् आत्मतः प्राण आत्मत आशा इत्यादिना स्वमहिम प्रतिष्ठितत्व सर्वात्मत्व सर्वकारणत्वात् कारणत्वादयो धर्मा उपदिश्यन्ते। तेषां परमेश्वर एव उपपत्तिः न प्राणशब्दोदिते जीवे। ततः परमेश्वर एव भूमा न अपर इति सिद्धम्। ननु पूर्वत्राधिकरणे निरञ्जनः परमं साम्यमुपैति इति मुक्तानां ब्रह्मसादृश्यम् अभिहितम्। ततो ब्रह्मणः सायुज्यम् उपगता मुक्तात्मानः तत्पृथक् पृथक् श्रुता वर्तन्ते इति सिद्धम्। यत्र नान्यत् पश्यति नान्यत् शृणोति नान्यत् विजानाति स भूमा इति भूमशब्दवाच्ये ब्रह्मणि दृष्टे तन्निष्ठभेदप्रतियोगि प्रपञ्चदर्शनादि निषेधः क्रियते। कथमिह साङ्गत्यम् इति चेत् भूम्नि प्रत्यक्षे नान्यत् पश्यति इत्यादेः अयमभिप्रायः निरतिशयसुखस्वभावे यस्मिन् साक्षात्कृते सुखान्तराश्ल सुखान्तराश्ल साक्षात्कृते सुखान्तराभिलाषेण रूपादिविषयदर्शनादौ न प्रवर्तते यन्मग्नः पुरुषः स भूमा ब्रह्म इति। ब्रह्मानंद लव परमाणवो हि विषयसुख विशेषाः। था हि श्रुतिः एतश्चैवानन्दस्यान्यानि भूतानि मात्राम् उपजीवन्ति इति। तस्माद् इह ब्रह्मणि न द्वैतनिषेध प्रसक्तिः। प्रपञ्चे सत्येव कथं मुक्तात्मानं पुरुषार्थस्य तस्य दर्शनं परिह्रियत इति न विचार्यम्। न हि मुक्तात्मानं प्राकृतप्रपञ्चो दर्शनविषयः किन्तु निरतिशयानन्दस्वरूपं ब्रह्मैव प्रपञ्चाकारेण दर्शनगोचरो अत्र ब्रह्म एव प्रपञ्चाकारेण दर्शनगोचरो भवति इति मुक्तस्य मुक्तदिशा इत्येव इदं सूक्ष्मैक्षिकया अत्र शाङ्कराद्वैते और पाशुपताद्वैते शैवाद्वैते ईश्वराद्वैते बहु सूक्ष्मः भेदः वर्तते। निर्दिशय आनन्दरूपं ब्रह्म एव प्रपञ्चाकारेण दर्शनगोचरो भवति और शाङ्कराद्वैते तु दर्शनगोचरः न भवति। भवति वा? न भवति स्वामी। न भवति। तथा हि श्रुतिः एतत् तत्तो भवति आकाशात् शरीर आकाश शरीरं ब्रह्म सत्यात्म प्राणारामं मन आनन्दम् इति तत्र आप्नोति स्वराज्यम् आप्नोति मनसस्पतिं वाक्पतिं ब्रह्मणस्पतिम् इत्यादिना मुक्तात्मा विज्ञान श्रोत्रपतिं विज्ञानम् इत्यादिना मुक्तात्मा प्रस्तुतः। तत्र वाक्पतिः इत्यादिना स्वाधीना प्राकृत अप्राकृत विशुद्ध वाग इंद्रियादि संबंध उक्तः। तस्य पुनस्तादृशावस्था प्राप्त्यनन्तरम् एतत् दृश्यभावं प्राकृत प्रपंच जालम् आकाश शरीरं चिदंबर प्रकाश शरीरं ब्रह्म इव भवति। तत्र प्राकृत प्रपंच जालम् आकाश शरीरं चिदंबर प्रकाश आकाश शरीरं दृश्यमानं तत्र दृश्यत्वम् अत्र उपलब्धिव्यपेक्षया उपलब्धि सामान्यात् दृश्यमानं प्राकृत प्रपंचजालम् आकाश शरीरं चिदंबर प्रकाश आकाश शरीरं ब्रह्मैव भवति इति तात्पर्य रहस्यार्थः। ततो मुक्तानां ब्रह्मणा सादृश्यं तत्समरसीभूत प्रपंचदर्शित्वं सर्वम् इति समीचीनम्। तो एतावता भौमादिकरणम् आसीत्। इतः अस्य शिवार्गमणिदीपिका श्वः अध्यक्ष्यामः स्वविचारयिष्यामः। जी स्वामी चरणः। अत्र अवलोक्यताम् दृश्यमानं प्राकृतप्रपञ्चजालाकारशरीरं चिदम्बर ये किं वर्तते प्रक्रियादशायां तु वाचस्पतिमतं शुभम्। सिद्धान्ते शाङ्कराद्वैतः अन्यतमः।
जी। और प्रक्रिया दशायां भवति पाशुपत मतानुसारी यद्वा शिवा शैवाद्वैत मतानुसारी ब्रह्मसूत्रस्य व्याख्या श्रेष्ठतरा भवति। जी। तत्र भवति आराधना परोऽयम् उत्तरमीमांसा भागः, आराध्य परोऽयम् उत्तरमीमांसा भागः, आराधना परः भवति पूर्वमीमांसा भागः। अत एव उभयोः पौर्वापर्यम् अपि अनेन सुष्ठु तत्र अनुमीयते। शाङ्कराद्वैते तु विशिष्टानाम् अधिकारिणाम् एव, ये केवलं निर्विण्णाः अतीव उत्तमाधिकारिणां कृते एव शाङ्कराद्वैतं भवति, तेषामेव तत्र प्रवेशः भवति। जी। अत एव दृश्यमानं प्राकृत तर्हि एव प्रोक्तं तस्य पुनस्तादृशा अवस्था प्राप्ति अनन्तरम् एतत् तस्य मुक्तजीवस्य तादृशावस्था आप्नोति स्वाराज्यम् आप्नोति मनसस्पतिम् इत्यादि आत्मसाक्षात्कारानन्तरं मोक्षस्य मुक्त्यवस्थायां मुक्ते अनन्तरं तस्य जीवस्य भवति। ये रामसुलाई न सन्निहिता किम्? आप भवान् शान्तु श्रवन्ति सन्तदा। ओहो। तो अत्र ततो मुक्तानां ब्रह्मणा सादृश्यं तब समरसी भूत प्रपंचदर्शित्वं सर्वं समीचीनं मुक्तानां ब्रह्मणा सादृश्यम् इति यत् प्रोक्तं तत्सादृश्यम् अत्र न भवति, तादात्म्यमपि न भवति, सादृश्यमपि न भवति, साक्षात् ब्रह्मभावः एव भवति, सद्वितीयत्ववर्ज्यम् एव ब्रह्मभावः भवति मुक्तानां वा बद्धानां वा। अत्र शिवतुल्यः जायते। यावत् यावत् तस्य देह यावत् देहपातं तावत् सु शिवतुल्यः, पश्चात् शिव एव केवलं। सिद्धान्ततस्तु शिव एव ब्रह्म सन् ब्रह्माप्येति, एवम् एव यहापि शिवः सन् शिवम् शिवम् अप्येति। स्वामिचरणाः सिद्धान्ततस्तु उपाधिरेव प्रतिबन्धकः। सति ज्ञाने उपाधेः विलयः नाशः वा तदा ऐक्यमेव भवति। भेदस्तु अपरमार्थे परमार्थस्य भेदनेव न भवति। जी। तब व्यवहारच्छेदः तु प्रपञ्चे तावत् सावधिकं प्रपञ्चस्य व्यावहारिकी प्रातिभाषिकी वा सत्तां स्वीकृत्य व्यवहारश्च यथावत् चलति। परमार्थे यदस्ति तत् अस्ति एव। ब्रह्मविद् ब्रह्मैव भवतीति उपाधिनिरासे तात्पर्यं सम्पादय। हाँ, ब्रह्मविद् तत्र ज्ञानेनैव ब्रह्मैव भवति। अत्र भवति इति सदैव भवति, पूर्वमपि आसीत् एव ब्रह्मज्ञानेनैव, यावत् न ज्ञातं तावदपि। किन्तु ब्रह्मशास्त्रादिका बहुसमयेन महावश्रवणादि तद् ब्रह्म एव भवति। तत्र अन्यत्र तस्य ब्रह्मव्यतिरिक्ते तस्य तादात्म्यं न भवति इत्यस्य अभिप्रायः। जी जी श्याम प्रकाश जी श्याम। तृतीया इति तृतीया विभक्तिः कस्मिन् अर्थे वर्तते इत्यस्मिन् तत्र नेट् सम्यक् न प्रचलति स्वामीचरणाः एवं प्रतिभाति। तत्र बहु कारकप्रकरणं येन सम्यक् अधीतं स एव एवम् अधिगन्तुं शक्यते। अच्छा जी, भवान् कैसा कनेक्ट इत्यत्र अस्माकं नेट् इत्यस्मिन् अपि बाधा भवति, कम्पायमानं भवति। तन्त्रालोकविवेके किं कृतं कालोत्थिता महादेव सानन्दानन्दिनी शिवा चिद्गहना युगमध्यस्था अक्षराक्षरगोचरा। ये सर्वापि कलाः, ये कति कलाः सन्ति
यत्र नयकला एतासां सर्वासां कलानाम् अधिष्ठात्री भवति सृष्टिकार्य। कल इति तथापि निराकुला निराकुला एतं तो सांश सृष्टौ प्रलयेवा सर्वसंहारो घटते। प्रलये नैव सर्वसंहारः भवति। कालाग्निरुद्रः लयमेति यस्यां कालाग्निरुद्रः संपूर्णं दृश्यप्रपञ्चं संपूर्णं विश्वजातं भस्मसात् कृत्वा स्वयं यस्मिन् प्रविलीयते यदानीं प्रविलीयते तदानीं भवति सर्वसंहारः। तो सांस सृष्टौ इदानीं सृष्टेः अंशमात्रं सृष्टं तदानीं कालाग्निरुद्रः तत्र सर्वसंहारः न भवति। मुख्यलया इष्टविष्ट विलक्षण इव मुख्यलयः एव यत् आत्यन्तिकी प्रलयः यत्र बीजावस्थापन प्रविलापनं यथा आसमन्तात् प्रविलापनं भवति तत्तु कश्चित् विलक्षण एव कालस्यापि करणस्वभावायाः कालस्यापि करणस्वभावायाः कृते अन्यस्य कवनविचारस्य कः एव कालस्य कालम् अपि कवलये कालम् अस्ति तस्य कालं कबलीकृत्य या स्थित यदानीं स्थियते तदानीं भवति तदानीं भवति सर्वसंहारः। बहिर्परिक्षिप्तस्य जगतः शीघ्रग्रहणपूर्वकं संसारे एव सृष्टिकाल्या सर्वगोप्य अंशिकः कल्पः। तत्र सर्वगः सन्नपि तत्र आंशिकः कल्पः। कालस्य तत्र एक अंशमात्रस्य तत्र भवति संहारः अन्यथा कलयित्र्या काल्या एव पर्याप्ततया विशेषण विशिष्ट कालीनां व्याख्या। तो अन्यत्र विशेषण विशिष्ट अन्येषां सृष्टिकाली स्थितिकाली संहारकाली इत्यादीनाम् अनाख्य भाषा इत्यादीनां निरूपणं किमर्थं स्यात् यदि सृष्टि समकालिकं सर्वसृष्टौ एव सर्वस्य संहारस्यापि समावेशः भवति। अत एव यदि विशेषणविशिष्टे संहारे लीयते तर्हि सृष्टिकाले विशेषणविशिष्टे संहारे विलयः भवति तदानीं सृष्टिकाले। यद् उपनिषदाः तु भगवन् अत्तं वा इदं शरीरं मृत्युना जात एव सर्वं मृत्युना अत्तं तदैव सृष्टिसमकालिकम् एव संहारः जातः इति केषाञ्चित् मतं वर्तते किन्तु तादृशम् आंशिकम् एव संहारः भवति। अथ इदानीं नो चेत् यदानीं सृज्यते सृष्टिसमकालिकम् एव संहारः भवति तर्हि किमपि न जायेत। अथ इदानीं श्वासोच्छ्वासवायुमार्गं विहाय मध्यस्थितवायोः प्राणस्य श्वासः ये 12 अङ्गुलपरिमितं भवति कति भवन्ति मात्रा 12 अङ्गुलाः भवति तत्र 12 38 वा 38 अङ्गुलाः तो 17 मात्रात्मकः श्वासः 17 मात्रात्मकः निश्वासः श्वासनिश्वासयोः अन्तराले भवति सार्ध एकमात्रात्मकः उच्छ्वास और निश्वासयोरन्तराले और निश्वास उच्छ्वासयोरन्तराले सार्ध एकमात्रायाः तत्र व्यवधानं भवति। तदानीं भवति तत् सन्धिस्थानं भगवत्या कबलीक्रियते। प्राणापानौ ग्रसन निरदैः प्राप्यते ब्रह्मनाडि। सुषुम्नास्थानीया भगवती निर्गमागमम् अपोज्झितान्तरे निर्गमः श्वास बहिर्न निर्गच्छति अस्यैव नाम हठयोगी कैवल्यकुम्भक इति उक्तम्। और यदानीम् आगमः न भवति अर्थात बहिः प्रच्छर्दन विधारणाभ्यां प्राणानां प्रच्छर्दन विधारणयोः अन्तरालस्थाया वृत्तिः सा ग्रससि तस्यां सर्वं प्रतिष्ठितम् और तामपि कलां ग्रससि
हे अंबिके त्वं तां कलाम् अभिग्रससे लब्ध साम्य पवनाद्वया हतम् उभयोः बाणापानयोः संचारी साम्यता यदानीं भवति और वातचक्रम आहतम वातचक्रम अतितस्तुषी शिवे वातचक्रे प्राणपान प्यानुदान समान और नागकूर्म कृगल देवदत्त धनंजय इति दशवायुः मनोबुद्धि इत्यादि जीवात्मा परमात्मा इति अधिगमादाय वातचक्रम भवति द्वादश राश्यात्मकं वातचक्रम भवति नो चेत् अनेन वातचक्रेण प्रेरिताः एव सूर्यादयः तत्तत् राशिषु परिभ्रमन्ति न वा इदानीं वृषभार्गः चलति जी स्वामी। अनन्ता वृषभेरकः जी निर्यंता वृषभः परंतु सायंता मिथुनार्क मिथुनार्कः सायं च श्वः अद्य सायङ्काले न स्वामी न सायंता अच्छा आकाशे ग्रहस्य स्थितिः सायंता वर्तते स्वामी किरण इदानीं समये सच जी, तत्र मिथुनः और अन्यथा वृषभः वृषा- वृषार्का। विशार्क वृषार्क वृषः वातचक्रमदितस्तुषीये वातचक्रेणैव प्रेरिताः सर्वेऽपि गृहादयः तत्तत् राशिषु परिभ्रमन्ति तो तस्याधिष्ठात्री भगवती वर्तते अहं रुद्रेभिर्वसुभिश्चरामि अहम् आदित्ये ऋतविश्वदेवैः अस्य मन्त्रस्य ग्रहनक्षत्रादीनां प्रेरयित्री नियामिका अपि भगवती वर्तते इत्यस्य रहस्यार्थे एवं रहस्य आगमिकाः अस्य मन्त्रस्य एवं विधम् अर्थम् इच्छन्ति निर्गमागमम् अपोच्छितान्तरे श्वासप्रश्वासयोः निर्गम अगम एभ्यः एतान् विहाय अस्य अन्तरालस्था त्वं स्थिता त्वं हे अम्बिके त्वं स्थिताः अनयोः अन्तराले यदानीं श्वासः बहिर्न निर्गच्छति और अन्तः न आयाति अनयोर अन्तराले प्राणापानयोः सन्धिस्थाने स्थिता त्वं ग्रससि यस्त्वात् विश्वप्रपञ्चं कवलीकरोति स्वात्मनि प्रविलापयसि हे अंबिके अमृताद्भुत सामर्थ्यशालिनी ये तद्दिनं विचारितम् अस्माभिः अथेतिदानीं मूलाधारात् आज्ञाचक्रात् उपरि गत्वा सहस्रारचक्रात् क्षरन्तं सोमरसम् अमृतसहोदरं पिबन्तीं काली शक्तिं स्तौति कुण्डलिनी रूपेण भगवत्याः सूर्य अग्निचक्रात्मकत्वम् और अग्निचक्रात्मकत्वं अग्निचक्रात्मकत्वं सूर्यचक्रात्मकत्वं और चंद्रात्मकत्वं पुरा अस्य पूर्वोत्तरे चतुर्विंशतितमे श्लोके आसीत् तदनन्तरम् अवरोहक्रमे अवरोहक्रमे भगवती चिद्चन्द्रं यत् वर्तते उपरि किं नाम सहस्रारि तं दश्वा तं सन्दश्य सतस्तं यदानीं कुण्डलीशक्तिः तं सहस्रारचक्रे सादाख्यां करां दशति तदानीं ततः अमृतस्य स्रावः भवति तं च अमृतं पीत्वा भगवती अवरोहक्रमम् आसादति तस्मिन् या शिखान्तर्हुता शनिर्गता या शिखांतरहुताश निर्गता धामचक्रम विबंधति क्रमात् धाम चक्रम विबंधति क्रमात् ऊर्ध्वसोमरसपान दीपिता ऊर्ध्वसोमरसपान दीपिता सापि देवी कलये बहिस्थिताः कापि देवी कलये बहिस्थितः अत्रे बहिः यत्पदं बहुवारम् आगच्छति बहिक्षेपः इत्यादिकं तत्र कुण्डलिन्यां सम्पूर्णं निगृहीतं भवति षट्त्रिंशत् तत्त्वात्मकं प्रपञ्च तत्सत्त्वात्मकं षट्त्रिंशत् तत्त्वप्रपञ्च निगृहीता कुण्डलिनी भवति तो कलये बहिस्थिता बहिरिव स्थिता इति योजनया अर्थः सम्यक्
या शिखान्तरहुताश निर्गता धाम शिखान्तरहुताश निर्गता वह्निचक्ररूपिणी वह्निकुण्डलिनी धामचक्रविवन्दती क्रमा धामचक्रम सूर्यकुंडलिनी द्वादशात्मिका ऊर्ध्वसोमरसपानदीपिका ऊर्ध्वसोमः तस्योपरि चंद्रमसः षोडशकला और ततः अपि उपरि या साराख्या सप्तदशी कला भवति ततः श्रुतं ततः निर्गतं सोमरसं सोमरसस्य पानेन या अतीव दीपिता प्रहृष्टाः यत् संहार कृत्ये बहु किं भवति आर्भटी अपेक्षते सोमरसपा तत्र अस्य पानेन अमृतपानेन भवति तृप्तिः आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्ति तृप्तापि जगतीं स्व अभ्यन्तरगति विश्वप्रपञ्चं स्वाभ्यन्तरगतं विश्वप्रपञ्चम् अपि तर्पयति तर्ह्येव कुण्डलिन्याः सोमरसपानं भवति ऊर्ध्वसोमरसपानं सोमर अर्थात् सोम इति पदेन यज्ञे यत् सोमरसं तस्यत्र प्रसङ्गः नास्ति तत्र सोमः अभिशवने इत्यनेन सोमरसस्य उत्पत्तिर्भवति अत्र सोम नाम चंद्रमा सोमरसः सादाख्याकला सहस्रारी कुण्ड ततः यत् अमृतस्य यत् स्रावः भवति तस्य पानं सोमरसपानं तेन दीपिता तर्पिता सापि कुण्डलिनी सापि देवी कलये बहिस्थिता सापि अपि इत्यनेन यद्यपि सम्पूर्णं तस्य अभ्यन्तरे स्थितः तथापि तत् यद्यपि मेयकोटौ तस्यापि कुलकुण्डलिन्याः अपि मेयकोटौ कदानीं प्रवेशः न भवति यत् प्रमात्रप्रमाणप्रमेय इति त्रिकं सर्वं कुण्डलिन्यामेव निगृहीतम् अत एव सापि देवी कलये बहिस्थिताः सापि करते स्थितः इति पदम् एकवारम् अस्य विचारः क्रियते सर्वत्र बहिस्थितः अत्र ये अस्य अन्वयाद्येन पदेन स्यात् या इति स्त्रीलिङ्गं शिखान्तरहुताश निर्गतापि स्त्रीलिङ्गं धामचक्रमभिवन्दति इत्यपि क्रमात् धामचक्रमभिवन्दति यहापि स्त्रीलिङ्गम् ऊर्ध्वसोमरसपानदीपिता यहापि स्त्रीलिङ्गं सापि देवी कलये बहिस्थितः अत्र स्थितः इति पदं न क्वाप्यन्वयते शर्मभावः तो स्थिता इति मम मते तु स्थिता इति पदं समीचीनं प्रतीयते आचार्य एवमेव भवितुमर्हति तत्र यदि तत्र भवता भवत् अच्छा अनुवाद द्वितीयः स्थिति इति स्यात् तर्हि अपि सम्यक् अर्थः लगति सापि देवी कलये बहिस्थितिः भवत्याः या बहिर्मुखतया या स्थितिः सिसृक्षोन्मेष बहिक्षेपयुता या स्थितिः सापि कलये तामपि कलये इत्यपि समीचीनं प्रतीयते ये देवी तासान् दिव्यगुणयुक् स्थिता सन् अहं कलये इत्यपि अर्थं वर्तते भवतां स्वरूपं तत्र अहं स्थिता भवति सन्नद्धः सन् सा कला अहं कलये इत्यादि तत्र योगी पक्षे ग्रहीतुं शक्यते आचार्य लोकविनीतो उत्तरन्तरिदिना स्थितम् इति पाठः स्यात् स्वरूपमिति कलयेति यदि स्वरूपमिति वाक्यशेषत्वेन स्वीक्रियते तर्हि सापि देवी कलये बहिस्थितम् इति पाठः समीचीनम् स्थितः इत्यस्य तु कथमपि सङ्गतिः न लगति सत्यम् आचार्य स्थिता सन् अहं कलये इत्यर्थः आचार्य अहं बहिस्थितः कलया अहम् इत्यस्य सापि देवी कलये बहिस्थितः अहम् इत्यनेन अन्वयः स्यात् एवम् अहं बहिस्थितः सापि कलये अर्थात् भवती तत्र बहिस्थितः अहं कलये एवमपि भावापन्न सन् टीका सन् अहं कलये व्युपरिशाम् सत्यम् आगे यतो हि कलयिवस्ता अम्ब मातः इत्यादि पदेन
ये देवी दीपनोयुक्तेऽपि परपीडनोद्यत दानवानां न्यायवदोदीप्ते शिखानां मध्ये निवासशीलो यो हुताशो अग्निः ततो निर्गता यातुम् अग्निः सप्तशिखास्ताौ तासु अग्निर्निवासः ततो निर्गत्य ऊर्ध्वगमनोद्यताशक्तिः धामचक्रं भिनत्ति धामचक्रस्तु महानय प्रकाशे सौरधाम प्रवणो हि खेचरी प्रसरः चंद्रधाम प्रसरश्च भूचरी प्रसरः वटन्तिधाम प्रसरश्च संहार भक्षिणी प्रसरः समस्त धाम अधिष्ठातारो आद्यन्तौ इति धामक्रमः पीश धाम मंत्र इति धाम इत्यनेन प्रायशः धाम इत्यनेन केचरी प्रसरः भूचरी प्रसरः संहार भक्षिणी संहार भक्षिणी प्रसरः मुन्निधाम प्रसरः भवति भक्षिणी समस्तधामम् अधिष्ठातारौ आद्यन्तदेवी प्रसरौ इति धामक्रमः धामक्रम एव धामचक्रं मन्त्रचक्रं पीठचक्रं धामचक्रं तद् अवभिन्दति भेदं कुर्वति क्रमात् ऊर्ध्वं सह कमलादस्रवन्तं स्तोमरसं पीत्वा दीपिता प्रकाशिता प्रकाशिता स्वपदं प्राप्य अन्येषामपि मार्गदर्शनं कुर्वती महन् महत्त्वं पुष्णाति एवमताप्यस्य समीचीनं सार्गदृष्ट्या वैस्थिरं कुण्डलिन्याभ्यन्तरे स्थितः एकः साधकः ततो बहिः आत्मानं भावयितुं न शक्नोति तदेव ऊर्ध्वकुण्डलिन्या प्रान्तभूमिः शरीरे जन्माधारचक्राभ्यां पर्यायक्रमेण अक्रमेण वा उदितः शाक्तप्रवाह पवनाधारमनाहतं प्राप्य ततः पंचदाहुदयोन्मुखो लक्ष्यते शैवागम विज्ञान प्रसिद्धं धामवर्ण संवित चक्रण क्रमनाम्ना चक्रत्रयम् विश्वस्मिन् सर्वे पदार्थाः धामवर्ण संवित क्रमे विभक्ताः सन्ति अत्र धामनाम्नो रूपं वर्णस्य पर्यायः विश्वान्तर्गताः सर्वे पदार्थाः संविदम् अवलम्ब्य एव सद् परिचीयन्ते सत्तां प्रतिलभन्त इति तदर्थः वृन्दमः चक्रक्रमेण वर्णचिद्भासां पर्यायतया व्याह्रियन्ते अग्रे पठितुं शक्यते जी स्वामी चरणा तन्दकतहनरक्षीरेण शलिखम् येषाम् ऊर्ध्वं भवति कन्दं मूलकन्दं नाविता मेडता तयङ्गुलं नाविता द्योङ्गुलं मतस्ताः कन्दचक्रम् मूलकन्दनावे हृदयकण्ठतालु और भ्रूमध्य ललाट इत्यादि क्रमेण येषां 13 चक्राणि भवन्ति काश्मीरकानां क्रम सैव ब्रह्मरन्ध्रे ब्रह्मवीरे पर्वताख्यया विलसति अग्निचक्रात् निर्गत्य धामचक्रं हित्वा ब्रह्मरन्ध्रगता संवित् सकलं ज्ञेयं स्वात्मनि प्रविलाप्य संविनमात्रतया विराजते तर्ह्येव अभीति प्रोक्तम् यद्यपि स्वात्मा भेदेन विमर्श प्रत्यवमर्शेण एधिकी भूत्वा तादात्म्यपन्नः तत्र भवितुमर्हति किन्तु व्युत्थानदशायामपि द्वैत विगलनेन केवलं शक्तिदशां ध्यायिनां हृदि शक्तित्वेन प्रकाशानन्दमूर्तिचक्रेषु सृष्टिस्थितिसंहारा व्याप्ताः सन्ति प्रकाशानंद इति प्रकाशमूर्ति आनंद प्रकाशमूर्ति प्रकाश चक्रम आनंद चक्रम मूर्ति चक्रम
प्रकाशचक्रम् आनन्दचक्रं तत्र भवति मूले, प्रकाशचक्रं भवति नाभीत्यादौ, आनन्दमूर्तिचक्रं भवति ललाटे, और ये सृष्टिसंहारा व्याप्ता भवन्ति। अर्थात् प्रकाशचक्रे सृष्टिः, आनन्दचक्रे स्थितिः, मूर्तिचक्रे संहारः। कंदगतम अनलज्योतिः शरीरे नहि स सर्गिकम चंद्रादयस्तु कल्पना कल्पिता लाक्षणिका वा। तो ये अनल ज्योति शरीर में सर्विकम सर्वेषां, ये शरीरे भवति एव अनलः, किं शरीरे जातनाग्निः तस्य भो वैश्वानरादि विद्या तत्र जगदाग्निः सर्वेषां भवति, तो नैसर्गिकं सौरचन्द्रादयस्तु कल्पिता लाक्षणिका वा। ये सौरचन्द्रादयः अपि कल्पिता लाक्षणिकाः भवन्ति, न तु कल्पिता। और मोध्वनि स्वामीचरण नेटवर्क इत्यत्र धन्यवादः न वर्तते स्वामीकरण। जी तत्र ये सौर अग्नि सर्वेषां जठराग्निरूपेण भवत्येव शक्तिः विराजमाना। तो अग्निचक्रम और चंद्रचक्रम लाक्षणिकम एव भवति, काल्पिकं तु न भवितुमर्हति। यदुक्तं साम्बेन तिष्ठति अंतर बहिरपि च जगत् भासयन् द्वादशात्मा। यथा राशयः सूर्यादयः बहिष्ठाः बहिस्थिताः, तथैव स्वशरीरेऽपि स्थितः। अत्र ये शरीरं त्वं न ये किं नाम स्वदेहोद्भूताभिर्घृणिवर्णिमाद्याभिरविता निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः इत्यस्य लक्ष्मीधरी टीका अवलोकनीय। तत्र सर्वेषाम् एव ग्रहनक्षत्राणां यथा पिण्डे भवति, मिथा ब्रह्माण्डे भवति, तथैव पिण्डेऽपि एतासां सर्वेषां स्थितिर्भवति। अत एव लाक्षणिकम् एव, न तु काल्पनिकम्। सैव ब्रह्मरन्ध्रे ब्रह्मविले परपदाख्यया विलसति अग्निचक्रान् निर्गत्य धामचक्रं भित्त्वा धामचक्रं, ये पुनः अत्र धामचक्रम् अपि ये भवति द्वादशात्मकं सूर्यमण्डलमेव। सैव्रमरन्ध्रे ब्रह्मविले परपदाख्यया विलसति अभिसत्ता यद्यपि स्वात्मा भेदेन यदि योगी व्यतिरिक्तानां तत्त्वबोधगम्यः नास्ति विषयः, अतएव बहिस्थितः अहं बहिस्थितः सन्नपि भवति एवं विधाम् आराधयामि ध्यायामि इति वा अत्र स्थितः इति पदस्य निगूढोऽभिप्रायः। एषा संवित् सामरस्य सारविष्टः इति प्रतिभाति, तदैव तस्याः संवित्त्वं यदसौ स्वात्मनैव तिष्ठन्ति विश्वपरमार्शतक्षा। अस्या एव विसर्गः स्पन्दो हृदयं विसर्ग इत्यादयः सहस्रशोकपदेश्याः। सा परबोधात्मक शिवस्य अभिन्ना शक्तिः परदशायाम् एकीभावेन शक्तिमत्तिति द्वैधविगलनेन केवलं शक्तिदशां ध्यायिनां हृदि शक्तित्वेन शिवभक्तानां हृदि परमशिवत्वेन स्फुरति। वस्तुगत्या एकस्यैव परतत्त्वस्य शिवशक्तीति कल्पितविभागः कृतो विद्यते। एकस्मिन्नेव वस्तुनि शिवशक्ति विभागकल्पनां कुर्मः। गजवृषभयोराकृति आलेख्य विशेषे, गजवृषभयोः कश्चित् आकृति आलेख्या भवति, तस्मिन् एकस्मात् पार्श्वात् अवलोकिते सति गजः प्रतीयते, अपरश्वात् अवलोकिते सति वृषभः प्रतीयते। एवमेव सुशिक्षोन्मेष मुखेन शिशिक्षा प्रामुख्येन शक्तिः प्रदीयते, संहारमुखेन
शिवः प्रतीयते। वस्तुतः उभयोः अविनाभावः इति यावत्तु सकलागम सिद्धान्तः, यामल सिद्धान्तः। न तत्र कश्चित् संकोचो विकासो वा भवति, स्वातन्त्र्यबलादेव तत्र संकोच विकासाः भासन्ते। संकोच विकासः तत्र क्वचित् संकोच विकास हेतोरभावात् केवलं स्वशक्त्या स्वातंत्र्य शक्ति सबलितः शिवः इच्छामात्रेणैव तत्र संकोच विकासः अंतर्भाव बहिर्भाव इत्यादिषु प्रसज्यते। वस्तुतः तत्र संकल्पमात्रे एकस्यैव परतत्त्वस्य शिवशक्तीति न तत्र कश्चन संकोचो विकासः स्वस्वातन्त्र्य बलादेव तत्र संकोच विकासाः प्रभासन्ते। संविद विश्रांति मंतरेण ही न किंचिदपि भवेत। तो तत्र संकोच विकास क्रमः अभी तावदेव भवति यावत् परमेश्वरः स्वातंत्र्य शक्ति सबलिता। यदानीं स्वातंत्र्य शक्तिमपि स्वस्मिन् प्रविलाप्य परमेश्वरः निस्तरंग समुद्रवत् स्वस्मिन्नेव सप्रकाशात्मना अवस्थितः तदानीं किमपि न भवति, किंचित् अपि न भवति। अर्थात् तत्र पंचकृत्यादीनां यद्वा वामा ज्येष्ठा रौद्री इत्यादीनां वाची किम् आर्धी शाब्दी वा सृष्टिः न स्फुरति। अत एव उच्यते यत् तत्र नहि विश्रान्तं तन्नभः कुसुमायते। यावद् विश्रान्तं तावत् किमपि न भवति। यदि विश्रान्तिर्न भवति सशिक्षोन्मेषः तत्र किं भवति, ज्ञानेच्छा क्रिया इत्यादीनां प्रसरः भवति, तन्नभः कुसुमायते। तो विश्रान्तं विना तत्सर्वं गगनकुसुमोपमः। किन्तु गगनकुसुमोपमः अत्र असम्भूतिः यदा बौद्धानाम् असम्भवः। और ये येषां किं भवति प्रमाणं, बौद्धानाम् असम्भवः असम्भव एकं प्रमाणं भवति, अस्माकम् असम्भव इति प्रमाणं भवति एव। षट्प्रमाणेषु असम्भवः असम्भूतिः अपि भवति। अनुपलब्धि न वा अनुपलब्धि अनुपलब्धि एव। अनुपलब्धि प्रमाणं। तो यद्यपि गगनकुसुमः नानुपलब्धं तथापि येषां मते कः सद्भावः गगनकुसुमात् कुसुमस्य सद्भावः विशेषः न भवति। तो यावत् विश्रान्तिः तावत् तो किमपि न स्फुरति। और यदि विश्रान्तिः तन्नभः कुसुमायते, गगनकुसुमस्यपि सद्भावः भवति। अथ इदानीं सूक्ष्मतः समारभ्य स्थूलपर्यन्तं जगद् विवृण्वन् शक्तिरेव सर्वं कलयित्वा अन्ते उन्मनीत्वं गच्छति। सा एव शक्ति सर्वं कलयित्वा समनीदशायां सा एव शक्ति उन्मनी भावं गताः तद् तस्याः सर्वशक्तिमत्तां वर्णयति। उन्मनी अवस्थापन्ना आपन्नायाः शक्तिरेव सर्वसत्त्वं सर्वशक्तिमत्त्वम् अस्मिन् श्लोके उच्यते महाकविना। बर्हिणोण्डरसवत् यदन्तरे दर्हिणोऽण्डरसवदयदन्तरे शब्दतः प्रभृति चित्रितासनम् शब्दतः प्रभृतिचित्रितासनम् अर्धपञ्चकमसौ त्वमुन्मनी अर्थपञ्चकमसौ तम उन्मनी सन्धिपूर्वपदकल्पकस्मरी। सन्धिपूर्वपदकल्पघस्मरी। तस्यैवं संक्षेप यत् अस्य किं शब्द अस्य शब्दयोजना एवं भविष्यति कि त्वम् उन्मनी अवस्थां प्राप्तः अर्थपञ्चक अर्थात् पंच अर्थपञ्चकम् अत्र अनेन भूतपञ्चकम् एव तावत् अर्थः कृतम् इत्यः। किन्तु अर्थपञ्चकम् असौ ये शब्दतः प्रवृत्ति चित्रितासनम शब्दम आरभ्य और शब्दम आरभ्य अर्थपंचकम शब्द स्पर्श रूप रस गंध इत्यादि भ्यः अतीतः ये एतानि सर्वाणि बर्हिणोर अंडरसवत् मयूरांडरसन्यायेन। यद मयूरांडे यदि कश्चित् मयूरांडं स्फोटयित्वा तस्य अभ्यन्तरे किमपि तरलं पदार्थं मिलति, जलवत् तस्मिन् किमपि वर्णादिकं न भवति, न सन्ति। किन्तु तस्मिन् मयूरांडरसे बर्हिणः मयूरस्य शिखा
और पिच्छ इत्यादि नीलपीतादि वैचित्र्यं तस्मिन् भवति, निगृहीतं भवति। एवमेव शब्दम् आरभ्य चित्रितासनम् अर्थपञ्चकं यत्किमपि शाब्दीयार्थी वा सृष्टिः वर्तते सन्धिपूर्वपदकल्पघस्मरि त्वम् उन्मनी अवस्थारूपिणी भवत्याः पूर्वपदं किं समनी अवस्था। समनी अवस्थायां यत्किमपि तत्र प्रपञ्चजालं विद्यते तत्र उक्तम् उन्मनी अवस्थायां सहस्र विकल्पसहस्रैः विकल्पसहस्रजालैः आवृतः भवति कः जीवः। तो तत्र जालान् पूर्वपदकल्प अर्थात एतान् सर्वान् युगपद एव भवति आत्मसात् करोति नुन्मनी अवस्थायां। घस्मरि उन्मनी त्वमेवासि तत्पदलोककल्पस्य तत्र एकैकं कृत्वा इहापि एकैकं कृत्वा यथा वैयासिक्य लय प्रक्रियायां पृथिवी या तु गंधम वैयासिक्य प्रक्रिया महाभारते वर्तते। ये शंकराद्वैतात् अपि बहु प्राचीना प्रक्रिया वर्तते। तस्मिन् एकैकस्य पदस्य पूर्वतरे प्रविलापनं विद्यते, किन्तु तया रीत्यापि तत्र उन्मनी अवस्थायां प्रवेशः न भवति। अतएव उन्मनी अवस्था रूपिणी भगवती सर्वान् संपूर्णं मयूराण्डरसन्यायेन पश्यन्त्यादि दशायां यत्किमपि प्रपञ्च जातम् अर्थपञ्चकम् और शब्दपञ्चकम् यत्किमपि तत्र वर्तते तत्सर्वं युगपदेव भगवत्या आत्मसात् क्रियते। साधकेन केवलं भक्तिपूर्वकं भगवत्याः शरणापन्नः स्थीयते, तेन योगफलम् अपि भगवती साधकाय भक्ताय अंजसैव वितरति इति मयूरण्ड रसदृष्टान्तेन शक्त्यात्मकत्वस्य परतत्वात्मकाभिधाने स्थिरीकृते तस्य सर्वोत्तीर्णत्वेपि सर्वात्मकतया साधु समर्थिता भवति। रोवनम् जी स्वामी जी ना। इदानीं संहारस्वरूपं वर्णयन् मातरं स्तौति आत्मभावमखिलस्य जगमुषी आत्मभावमखिलस्य जगमुषी त्वं शिवे निरवधिः सदोदिता त्वं शिवे निरवधि सदोदिता भावसंहृति निमेष विग्रह भावसंगृति निमेष विग्रह निरितं कलयसि ह्यनावृतिः। संगतं कलयसि ह्यनावृतिः। एतावता सृष्टिकाल्याः एव निरूपणं जातम्। इदानीं संहारकाली स्तूयते। सा संहारकाली अनावृतिः संहृतं कलयसि संपूर्णं आत्मभावमखिलस्य जगमिषि त्वं शिवे निरवधिः सदोदिता निरवधिः त्वम् अखिलस्य आत्मभावं जगमुषि सर्वेषामेव आत्मभावम् अर्थात स्वस्वभावत्वेन सर्वो जनाः भगवतीं जानात्येव स्वात्मभावं भगवती सर्वेषां सर्वात्मभावं प्राप्ता, किन्तु सर्वेपि भगवत्या अननुग्रहीता स्वात्माभेदेन भवतीं न जाना। दीक्षितर्येव श्वाभूते उत्थाय अस्माभिः उच्यते अहं देवी न चान्योऽस्मि ब्रह्मैवाहं न शोकभाक् आवयोरन्तरं देवी नश्यतु आज्ञाबलात् तव। ये आज्ञाबलं यदानीं भगवत्याः दीयते तदानीं आत्मनः स्वात्माभेदेन भगवत्याभ्युपगमः भवति। तावत् भगवती केवलम् उपास्याकारतया निरङ्कारास्पदत्वं प्राप्ताः नानाविधाः मंत्र वर्ण यंत्र विग्रह इत्यादि रूपेण भगवत्याः उपास्यत्वं भवति। वस्य टीकां श्वा विचारयिष्यामः। ओम नमो वं पदार्थाय कानां सिद्धि हेतवे सच्चिदानन्दप्रपञ्चाय शांत सच्चिदानंद रूपाय शिवाय परमात्मा। ओम नमः शिवाय सततं पंचकृत्य विधायिने नमो परमात्मा।